देवी चतुष्षष्ट्योपचार मानस पूजा स्तोत्रम्। उषसि मागधमङ्गलगायनैः झटिति जागृहि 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 अतिकृपार्द्रकटाक्षनिरीक्षणैर्जगदिदं जगदम्ब सुखी कुरु। कनकमयवितर्धि शोभमानम् दिशि दिशि पूर्णसुवर्णकुम्भयुक्तम् मणिमण्डपमध्यमेहि माता मयि कृपया हि समर्चनं गृहीतुम्। कनककलशशोभमानशीर्षम् जलधरलम्बितमुल्लसत्पताकाम् भगवति सवसन्निवास हेतो मणिमयमन्दिरमेतदर्पयामि। तपनीयमयी सतुलिका कमनीया मृदुरोत्तरच्छवा नवरत्नविभूषिता मया शिबिकेयं जगदम्ब तेऽर्पिता। कनकमयवितर्धिस्थापिते तूलिकाढ्ये विविधकुसुमकीर्णे कोटिबालार्कवर्णे भगवति रमणीये रत्नसिंहासनेऽस्मिन् उपविशपदयुग्मं हेमपीठे निदेहि। मणिमौक्तिकनिर्मितं महान्तं कनकस्तम्भचतुष्टयेन युक्तम् कमनीयतमं भवानि तुभ्यं नवमुल्लोचमहं समर्पयामि। दूर्वायासरसिजान्वितविष्णो क्रान्तया च सहितं कुसुमाढ्यम् पद्मयुग्मसदृशे पदयुग्मे पाद्यमेतदुरलीकुरु मातः। गन्धपुष्पयवसर्षपदूर्वा संयुतं तिलकुसाक्षतमिस्रम् हेमपात्रनिहितं सहरत्नैर्भव्यमेतदुरलीकुरु मातः। जलजद्युतिनाकरेण जाति फलतः कोललवङ्गगन्धयुक्तैः अमृतैरमृतैर्विभाति सीतैर्भगवत्याचमनं विधीयताम्। निहितं कनकस्य सम्पुटे विहितं रत्नपिधानकेन यत् तदिदं जगदम्ब तेऽर्पितम् मधुपर्कं जननि प्रगृह्यताम्। एतच्चम्पकतैलमम्ब विविधैः पुष्पैर्मुहुर्वासितम् न्यस्तं रत्नमये सुवर्णचिषके भृङ्गैर्भ्रमद्भिर्वृतम्। सानन्दं सुरसुन्दरीभिरभितो हस्तैर्धृतं तन्मया केशेषु भ्रमरभ्रमेषु सकले श्वङ्गेषु चालिप्यते। मातः कुङ्कुमपङ्कनिर्मितमिदं देहे तवोद्वर्तनम् भक्त्याहं कलयामि हेमरजसा सम्मिश्रितं केसरैः। केशेनामलकैर्विशोध्य विशदान् कस्तूरिकोदञ्चितैः नानन्ते नवरत्नकुम्भसहितैः संवासितोष्टोदकैः। दधिदुग्धघृतैः समाक्षिकैः सीतया शर्करया समन्वितैः स्नपयामि तवाहमादरा जननि त्वां पुनरुष्टवारिभिः। येलोसीरसुवासितैः सकुसुमैर्गन्धादितीर्थोदकैः
माणिक्यद्रवमौक्तिकामृतरसैः स्वच्छैः सुवर्णोद्यकैः मन्त्रान् वैदिकतान्त्रिकान् परिपठन् आनन्दस्मत्यादरात् स्नानं ते परिकल्पयामि जननी स्नेहात् त्वमङ्गीकुरु बालार्कद्युतिदाडिमीयकुसुम प्रस्पर्धि सर्वोत्तमम् मातः स्वं परिदेहि दिव्यवसनं भक्त्या मया कल्पितम् मुक्ताभिर्घटितं सुकञ्चिकमिदं स्वीकृत्य पीतप्रभम् तप्तस्वर्णसमानवर्णमतुलं प्रावर्णमङ्गीकुरु नवरत्नमये मयार्पिते कमनीये तपनीय पादुके सविलासमिदं पदद्वयम् कृपया देवि तयोर्निधीयताम् बहुभिरगरुधूपैः सादरं धूपयित्वा भगवति तव केशान् कङ्कतैर्मार्जयित्वा सुरभिभिररविन्दैश्चम्पकैश्चार्चयित्वा झटिति कनकसूत्रैर्झूटयन् वेष्टयामि संवीराञ्जनमिदमम्बचक्षुषोस्ते विन्यस्तं कनकशलाकया मया यत् तन्न्यूनं मलिनमपि त्वदक्षिसङ्गा ब्रह्मेन्द्राद्यभिलषणीयतामियाया मञ्जरीपदयोर्निधाय रुचिरां विन्यस्य काञ्चीं कटौ मुक्ताहारमुरोजयोरनुपमां नक्षत्रमालां गळे केयूराणि भुजेषु रत्नवलयश्रेणीं करेषु क्रमात् ताटङ्के तव कर्णयोर्विनिदधे शीर्षं च चूडामणिम् धम्मिल्ले तव देवि हेमकुसुमान्याधाय पालास्थले मुक्ताराजिविराजमानतिलकं नासापुटे मौक्तिकम् मातर्मौक्तिकजालिकां च कुचयोः सर्वाङ्गुलीषूर्मिका कट्यां काञ्चन किङ्किणीर्विनिदधे रत्नावतं संसृतौ मातः पालतले तवातिविमले काश्मीरकस्तूरिका कर्पूरागरुभिः करोमि तिलकं देहाङ्गरागं तव वक्षोजादिषु यक्षकर्धमरसं सिक्त्वा च पुष्पद्रवम् पादौ चन्दनवेपनादिभिरहं सम्पूजयामि क्रमात् रत्नाक्षतैः स्वां परिपूजयामि मुक्ताफलैर्वा रुचिरैरविद्धैः अखण्डितैर्देवि यवाधिभिर्वा काश्मीरपङ्काङ्किततण्डुलैर्वा जननि चम्पकतैलमिदं पुरो मृगमदोऽयमिदं पटवासकम् सुरभिगन्धमिदं च चतुस्समम् सपदि सर्वमिदं परिगृह्यताम् सीमन्ते ते भगवति मया सादरं न्यस्तमेतत् सिन्दूरन्ते हृदयकमले हर्षवर्षं तनोति बालादित्यद्युतिरिव सदा लोहिता यस्य कान्ति अन्तध्वान्तं हरति सकलं चेतसा चिन्तयैव मन्दारकुन्दकरवीरलवङ्गपुष्पै त्वां देवि सन्ततमहं परिपूजयामि जातिजपावकुलचम्पककेतकादि नानाविधानि कुसुमानि च ते त्वयामि मालतीवकुलहेमपुष्पिका काञ्चिनारकरवीरकैतकैः
कर्णिकारगिरिकर्णिकादिभिः पूजयामि जगदम्ब ते वपुः पारिजातशतपत्रपाटलैर्मल्लिका वकुलचम्पकादिभिः अम्बुजैः सुकुसुमैश्च सादरम् पूजयामि जगदम्ब ते वपुः लाक्षासम्मिलितैः सिताभ्रसहितैः श्रीवाससम्मिश्रितैः कर्पूराकलितैः स्थिरैर्मधुयुतैर्गोसर्पिषाल्लोडितैः श्रीखण्डागरुकुलप्रकृतिभिर्नानाविधैर्वस्तुभिः धूपं ते परिकल्पयामि जननी स्नेहात् रत्नालङ्कृतहेमपात्रनिहितैर्घोषर्पिषालोडितैः दीपैः दीर्घतरान्धकारविदुरैर्बालार्ककोटिप्रभैः आताम्रज्वलदूज्ज्वलप्रविलिसद्रत्नप्रदीपैः सदा मातः स्वामहमादरादनुदिनम् नीराजयाम्युच्छकैः मातः स्वां दधिदुग्धपायसमहासाल्यन्नसन्तानिकाः सूपापूपतिताघृतैः सवटकैः सक्षुद्ररम्भाफलैः येलाजीरकहिङ्गुनागरनिशा कौस्तुम्भरी संस्कृतैः शाकैः शाकमहं सुधाधिकरसैः सन्तर्पयाम्यर्चयन् सापूपसूपदधिदुग्धसिताघृतानि सुस्वादुभक्ष्यपरमान्नपुरःसराणि शाकोल्लसन्मरचजीरकबाक्लिकानि भक्ष्यानि भङ्क्ष जगदम्ब मयार्पितानि क्षीरमेतदिदमुत्तमोत्तमम् प्राच्यमाच्यमिदमुज्ज्वलं मधु मातर्रेतदमृतोपमं पया सम्भ्रमेण परिणीयतां मुहुः पुष्टोदकैः पाणियुगं खं च प्रक्षाल्यमातः कलदौत्तपात्रे कर्पूरमिश्रेण सकुङ्कुमेन हस्तौ समुद्वर्तय चन्दनेन अतिशीतमुसीरवासितम् तपनीयकलशे निवेशितम् पटपूतमिदं जिदामृतम् शुचिगङ्गामृतमम्ब पीयताम् जम्बाम्ररम्भ फलमिश्रितानि द्राक्षाफलाक्षौद्रसमन्वितानि सनालिकेराणि सदाडिमानि फलानि ते देवि समर्पयामि कूष्माण्डकोशातकि संयुतानि जम्बीरनारङ्गसमन्वितानि सबीजपूराणि सपादराणि फलानि ते देवि समर्पयामि कर्पूरेण युतैर्लवङ्गसहितैः कङ्कोलचूर्णान्वितैः सुद्वादुप्रमुखैः सगौरखधुरैः स्निग्धजातिफलैः मातर्केतकपत्रपाण्डुरुचिभिस्ताम्बूलवल्लीदलैः सानन्दं मुखमण्डनार्थमतुलम् ताम्बूलमङ्गीकुरु येलालवङ्गादिसमन्वितानि तकोलकर्पूरविमिश्रितानि ताम्बूलवल्लीदलसंयुतानि भोगानि ते देवि समर्पयामि ताम्बूलनिर्जितसुतप्तसुवर्णम् स्वर्णाक्तपूगफलमौक्तिकचूर्णयुक्तम् सौवर्णपात्रनिहितम् खदिरेण सार्धम् ताम्बूलमम्बवदनाम्बुरुहे गृहाण महति कनकपात्रे स्थापयित्वा विशालान्
डमरु सदृशरूपान् बद्धगोधूमदीपान् बहुकृतमदते शून्यस्य दीपान् प्रकृष्टान् भुवनजननि कुर्वे नित्यमारात्तिकं ते सविनयमददत्वा जानुयुग्मं धरण्याम् सपदि शिरसि धृत्वा पात्रमारार्थिकस्य मुखकमलसमीपे तेऽम्बसार्धं त्रिवारम् भ्रमयति मयि भूयात्ते कृपार्द्रः कटाक्षः अदबहुनिमिश्रैर्मौक्तिकैः स्वां विकीर्य त्रिभुवनकमनीयैः पूजयित्वा च वस्त्रैः मिलितविविधमुक्तां दिव्यमाणिक्ययुक्तां जननि कनकवृष्टिं दक्षिणां तेऽर्पयामि मातः काञ्चनदण्डतुण्डितमिदं पूर्णेन्दुबिम्बप्रभम् नानारत्नविशोभिहेमकलशं लोकत्रयाह्लादकम् भास्वन्मौक्तिकजालिका परिवृतं प्रीत्यात्महस्ते धृतम् चित्रं ते परिकल्पयामि शिरसि त्वष्ट्रा स्वयं निर्मितम् शरदिन्दुमरीचिकौरवर्णैर्मणिमुक्ता विलसः सुवर्णदण्डैः जगदम्ब विचित्रचामरैस्त्वा महमानन्दभरेण विजयामि मार्ताण्डमण्डलविभो जगदम्बयोऽयं भक्त्या मया मणिमयो मुकुरोऽर्पितस्ते पूर्णेन्दुबिम्बरुचिरं वरणं स्वकीया मस्मिन् विलोकय विलोलविलोचने त्वम् इन्द्रादयो नतिनतैर्मुकुटप्रदीपै नीराजयन्ति सततं तव पादपीठम् तस्मादहं तव समस्तशरीरमेता नीराजयामि जगदम्ब सहस्रदीपैः प्रियगतिरतितुङ्गो रत्नकल्याणयुक्तः कनकमयविभूषैः स्निग्धगम्भीरघोषः भगवति कलितोऽयं वहनार्थं मया ते तुरगशतसमेतो वायुवेगस्तुरङ्गः मधुकरवृतमस्तन्यस्तसिन्दूररेणुः कनककलितघण्टा किङ्किणी शोभिकण्ठः श्रवणयुगलचञ्चामरो मेघतुल्यो जननि तव मुदे स्यान्मत्तमातङ्ग एषः द्रुततरतुरगैर्विराजमानम् मणिमयचक्रचतुष्टयेन युक्तम् कनकमयममुम्बितानवन्तम् भगवति ते हि रथं समर्पयामि हयगजरथपत्तिः शोभमानम् दिशि दिशि दुन्दुभिघोषनादयुक्तम् अतिबहुचतुरङ्गसैन्यमेता भगवति भक्तिभरेण तेऽर्पयामि परिघीकृतसप्तसागरम् बहुसम्पत्सहितं मयां वदे विपुलं प्रबलं धरणीतलाभिदं दृढदुर्गं निखिलं समर्पयामि शतपत्रयुतैः स्वभावगीतैः अतिसौरभ्ययुतैः परागपीतैः प्रमरीमुखुरीकृतैरनन्तैर्व्रजनैः स्वां जगदम्ब विजयामि भ्रमरलुलितलोलकुन्तलाली विगलितमाल्यविकीर्णरङ्गभूमिः इयमतिरुचिरा नटी नटन्ता तव हृदये मुदुमातनोतु मातः मुखनयनविलासलोलवेणी विलसितनिर्जितलोलभृङ्गमालाः युवजनसुखकारि चारुलीला भगवति ते पुरतो नटन्ति बालः
ಭ್ರಮದಲ್ಲಿ ಕುಲತುಲ್ಯ ಲೋಲಧಮ್ಮಿಲ್ಲಭಾರ ಸ್ಮಿತಮುಖ ಕಮಲೋದ್ಯ ದಿವ್ಯ ಲಾವಣ್ಯ ಪೂರ ಅನುಪಮತಮ ವೇಷ ವರಯೋಷಾ ನಟಂತಿ ಪರಭೃತ ಕಲಕಂಠ್ಯೋ ದೇವಿ ದೈನ್ಯಂ ಧುನೋತು ಡಮರುಡಿಂಡಿ ಮಜರರ ಝಲ್ಲರಿ ಮೃದುರ ವಜ್ರಗಡಾದಯ ಝಟಿತಿ ಝುಂಕುರ ಝುಂಕೃತ ಝುಂಕೃತೈಃ ಬಹುಹೃದಯಂ ಹೃದಯಂ ಸುಖಯಂತು ತೇ ವಿಶಂಚೀಷು ಸಪ್ತಸ್ವರಾನ್ ವಾದಯಂತಿ ಸವದ್ವಾರಿ ಗಾಯಂತಿ ಗಂಧರ್ವಕನ್ಯಾಃ ಕ್ಷಣಂ ಸಾವಧಾನೇನ ಚಿತ್ತೇನ ಮಾತಃ ಸಮಾಕರ್ಣಾಯ ತ್ವಂ ಮಯಾ ಪ್ರಾರ್ಥಿತಾಸಿ ಅಭಿನಯ ಕಮನೀಯೈರ್ನರ್ತನೈರ್ನರ್ತಕೀನಾಂ ಕ್ಷಣಮಪಿ ರಮಯಿತ್ವಾ ಚೇತಯೇತ ತ್ವದೀಯಂ ಸ್ವಯಮಹಿಮತಿ ಚಿತ್ರೈರ್ನೃತ್ತವಾದಿತ್ರಗೀತೈರ್ ಭಗವತಿ ಭವದೀಯಂ ಮಾನಸಂ ರಂಜಯಾಮಿ ತವ ದೇವಿ ಗುಣಾನುವರ್ಣನೆ ಚತುರಾನೋ ಚತುರಾನನಾದಯಃ ತದಿಹೈಕಮುಖೇಷು ಜಂತುಷು ಸ್ತವನಂ ಕಾಸ್ತವ ಕರ್ತುಮೀಶ್ವರಃ ಪದೇ ಪದೇ ಯತ್ವರಿಪೂಜಕೇಭ್ಯಃ ಸದ್ಯೋ ಸ್ವಮೇಧಾದಿಫಲಂ ದದಾತಿ ತತ್ಸರ್ವಪಾಪಕ್ಷಯಹೇತುಭೂತಂ ಪ್ರದಕ್ಷಿಣಂ ತೇ ಪರಿತಃ ಕರೋಮಿ ರಕ್ತೋತ್ಪಲಾ ರಕ್ತತಲಪ್ರಭಾಭ್ಯಾಂ ಧ್ವಜೋದ್ವರೇಖಾ ಕುಲಿಸಾಂಕಿತಾಭ್ಯಾಂ ಅಶೇಷ ಬೃಂದಾರಕವಂತಿತಾಭ್ಯಾಂ ನಮೋ ಭವಾನಿ ಪದ ಪಂಕಜಾಭ್ಯಾಂ ಚರಣ ನಳಿನ ಯುಗ್ಮಂ ಪಂಕಜೈ ಪೂಜಯಿತ್ವಾ ಕನಕ ಕಮಲಮಾಲಾಂ ಕಂಠದೇಶಯರ್ಪಯಿತ್ವಾ ಶಿರಸಿ ನಿವಿಹಿತೋಯಂ ರತ್ನಪುಷ್ಪಾಂಜಲಿಸ್ತೆ ಹೃದಯ ಕಮಲ ಮಧ್ಯೆ ದೇವಿ ಹರ್ಷಂ ತನೋತು ಅಧ ಮಣಿಮಯ ಮಂಚಕಾಭಿರಾಮೆ ಕನಕಮಯ ವಿತಾನ ರಾಜಮಾನೆ ಪ್ರಸದ ಗುರುಧೂಪ ದೀಪೇತಿಸ್ಮಿನ್ ಭಗವತಿ ಭವನೆ ಸ್ತುತೆ ನಿವಾಸಃ ಏತಸ್ಮಿನ್ ಮಣಿರಚಿತೆ ಸುವರ್ಣಪೀಠೆ ತ್ರೈಲೋಕ್ಯಾಭಯವರದೌ ನಿಧಾಯ ಹಸ್ತೌ ವಿಸ್ತೀರ್ಣೆ ಮೃದುಲತರೋತ್ತರಚ್ಛದೇಸ್ಮಿನ್ ಪರ್ಯಂಕೆ ಕನಕಮಯೇ ನಿಷೀದ ಮಾತಃ ತವ ದೇವಿ ಸರೋಜ ಚಿಹ್ನಯೋಃ ಪದಯೋರ್ನಿರ್ಜಿತ ಪದ್ಮರಾಗಯೋಃ ಅತಿರಕ್ತತರೈರಲಕ್ತಕೈಃ ಪುನರುಕ್ತಾಂ ರಚಯಾಮಿ ರಕ್ತತಾಂ ಅಧ ಮಾತರುಷಿರವಾಸಿತಂ ನಿರತಾಂಬೂಲರಸೇನ ರಂಜಿತಂ ತಪನೀಯಮಯೇ ಹಿ ಪಟ್ಟಕೆ ಮುಖತಾಂಬೂಲರಸಂ ವಿಧೀಯತಾಂ ಕ್ಷಣಮದ ಜಗದಾಂಬ ಮಂಚಕೇಸ್ಮಿನ್ ಮೃದುತರತೂಲಿಕಯಾ ವಿರಾಜಮಾನೆ ಅತಿರಹಸಿ ಮುದಾ ಶಿವೇನ ಸಾರ್ಧಂ ಸುಖಶಯನಂ ಕುರು ತತ್ರ ಮಾಂ ಸ್ಮರಂತಿ ಮುಕ್ತಾಕುದೇಂದು ಗೌರಾಂ ಮಣಿಮಯ ಮಕುಟಾಂ ರತ್ನತಾಟಂಕಯುಕ್ತಾ ಮಕ್ಷಸ್ರಪುಷ್ಪಹಸ್ತಾಮಭಯವರಕರಾಂ ಛಿದ್ರಚೂಡಾಂ ತ್ರಿನೇತ್ರಾಂ ನಾನಾಲಂಕಾರಯುಕ್ತಾಂ ಸುರಮಕುಟಮಣಿಜ್ಯೋತಿತಸ್ವರ್ಣಪೀಠಾಂ ಆನಂದಾಂ ಸುಪ್ರಸನ್ನಾಂ ತ್ರಿಭುವನ ಜನನೀಂ ಚೇತಸಾ ಚಿಂತಯಾಮಿ ಏಷಾ ಭಕ್ತ್ಯಾ ತವ ವಿರಚಿತಾ ಯಾ ಮಯಾ ದೇವಿ ಪೂಜಾ ಸ್ವೀಕೃತ್ಯೈನಾಂ ಸಪದಿ ಸಕಲಾನ್ ಮೇ ಪರಾಧಾಂ ಕ್ಷಮಸ್ವ ನ್ಯೂನ್ಯಂ ಯತ್ತತ್ತವ ಕರುಣಯಾ ಪೂರ್ಣಯಾಮೇತು ಸದ್ಯಃ ಸಾನಂದಂ ಮೇ ಹೃದಯ ಕಮಲೆ ನಿತ್ಯಂ ನಿವಾಸಃ पूजामि यां यः पठति प्रभाते मध्याह्नकालेऽप्यथवा प्रदोषे
ధర్మార్థకామాన్ పురుషోభ్యుపైతి దేవావసానే శివతాముపైతి. పూజామిమాం పఠేన్నిత్యం పూజాం కర్తుమనీశ్వరః పూజాఫలమవాప్నోతి వాంఛితార్థాం చ విందతి. ప్రత్యహం భక్తి సంయుక్తో యః పూజనమిదం పఠేత్ వాగ్వాదిభ్యः ప్రసాదేన వత్సరాత్ స కవిర్భవేత్. ఇది శ్రీ శంకరాచార్య విరచిత దేవి చతుషష్ట్యోపచార మానస పూజాం సమర్పయామి. మన ఛానల్లో ప్రసారమవుతున్న అన్ని భక్తి కార్యక్రమాలు మరియు ఇతర కార్యక్రమాల లింకు మీ మొబైల్కి రావాలి అనుకుంటే డిస్క్రిప్షన్లో ఉన్న మా వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి. అన్ని భక్తి కార్యక్రమాలు మిస్ కాకుండా వీక్షించండి. ఆ భగవంతుని కృపకు కరుణకు పాత్రులవ్వండి. మా కార్యక్రమాలను వాట్సాప్ గ్రూప్లోను, టెలిగ్రామ్ గ్రూప్లోను మరియు ఫేస్బుక్ పేజ్లోను కూడా వీక్షించవచ్చు.